वाद्यं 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 पादयोनिदमन्त्र सह चन्दनं च पुष्पं दक्षिण ब्राह्मणस्य दक्षिणं प्रथमं ब्राह्मणने संन्यासीओ તેમનો પેલો જમણો પગ ચડાવવાનો અંગૂઠા ઉપર પાદયોનિદમન્ત્ર સહ ચંદनं ચ પુષ્પમ અર્ઘો અર્ઘો ત્યાં પકડી રાખવાનું અને હું કહું એટલામ સીધું ગુરુ મહારાજના ચરણોમાં અહીં મૂકી દેવાનું ત્યાં પડવાની એ રીતે બે હાથે પકડો એનો અર્ઘ એ રીતે પકડાય ओम आवस्तजुखमादिस गंधपुष्प अर्घ तस्मात् उच्यते अर्घं गंधपुष्पाक्षतयुतं ओम आवस्तजुखमादिस सर्वान् कामान् अवाप्नवानि नीलयनभिमन्त्रयते समुदरं वप्रहिणो विश्वान्योनिमविलज्जलाविष्टास्मानं वीरामापराशेषिमत्वयः अर्घो अर्घो अर्घः प्रतिगृह्यतां प्रतिगृह्णामि स्वस्तिनेति आचार्य गुरुवे अर्चनं कुर्यात् स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नरो अरितनेमिः स्वस्ति नो बृहस्पतिर्दधातु अरिवाद्युमद्विवादिगतो मथने गोदधीलय च वसरे तप्रजा तदस्मासुरविण देहि चिद्राम्मा वदन्तजवप्रिया अधो भदो विप्राणविदयामदीयो जन्विन्द्रदे हरि ध्यानं कुर्याद हस्ताभ्यां पुष्पांजलिमादाय मध्यपीठु पर हस्ताभ्यां पुष्पांजलिमादाय હું કહું એટલે ધ્યાન કરવાનું ભૂતનું સ્મરણ કરવાનું બ્રહ્મસ્થાન સરોજ મધ્ય વિલસત ચીતં સુપીઠસ્થિતાં સ્ફુર્જત સૂર્યરુજિમ્બરા ભયકરં कर्पूरकुन्दोज्ज्वलं स्नेहं स्रग्वसनानुलेपनयुतं विद्युद्रुजाकान्तया संश्लिष्टार्धतनुं प्रसन्नवदनं वन्दे गुरुं सादरं मोहध्वान्दमदान्दविग्रहवतां चक्षुंशिचोन्मीलनं न्यश्चक्रे रुचिराणि तानि च महाज्ञानाञ्जनाभ्यञ्जनैः व्याप्तं यन्महता जगत्त्रयमिदं तत्त्वप्रबोधोदये तं वन्दे शिवरूपिणं निजगुरुं सर्वार्थसिद्धिप्रदां ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा सच्चिदानन्दनामे गुरुवे नमः ध्यायामि सर्वोपचारे पुष्पमालां समर्पयामि सच्चिदानंद जी महाराज की जय गुरुदेव महाराज की जय छेल्ली गुरु महाराज ની પ્રાર્થના કરવાની એમના ચરણોમાં મસ્તક નમાવો ઓમ ગુરુભ્યો નમઃ જય ગુરુ જરા નમસ્કાર